परिशिष्टः संख्यावाचक शब्दाः एकः द्वौ त्रयः चत्वारः पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत्। दैनिक वस्तूनि व्यवहारिक शब्द संस्कृत शब्द अलमारी काष्ठ मंजूषा कलम लेखनी हथौड़ी अयोधनः टूथपेस्ट दंतपिष्टम साबुन फेनिलम कड़ाही कटाहः चटाई कटः लाठी यष्टिः बाल्टी उद्वर्तने कुदाल कुद्दालः गिलास चषकः किताब पुस्तकम कुर्ता कंचुकः दुपट्टा उत्तरीय वस्त्रम कंबल कंबलः रूमाल करवस्त्रम लिफाफा वेष्टित पत्रम साइकिल पादयानम पतीली पाकस्थाली वस्त्र वसनम कंगन कंकणम तराजू तुला बेंच काष्ठासनम रबर घर्षकः चाय चायम काजल कज्जलम कप चषकम आटा चूर्णम चादर प्रच्छदः जूता उपानहः छाता छत्रम बर्तन पात्रम चम्मच चमसः दीपक दीपकः छुरी क्षुरिका चूल्हा चुल्लिका छेनी वृश्चनः थाली स्थालिका कॉपी संचिका बिस्तर आस्तरम टोपी शिरस्त्राणम ओवरकोट बृहतिका पजामा पादांशुकम दियासलाई दीपशलाका तखत काष्ठफलम पेंट आप्रपदीनम मोजे पादत्राणम अंगूठी मुद्रिका कुर्सी आसंदी मेज फलकम ब्लैकबोर्ड कृष्णपट्टः स्लेट पेंसिल अश्मवर्तिका चूड़ी काचवलयम गेंद कंदुकः घी घृतम दाल द्विदलम फर्नीचर उपस्करः आईना दर्पणः शीशा काचम झाड़ू सम्मार्जने हार हारः कंघी प्रसाधने पलंग पर्यंकः फावड़ा खनकः लोटा करकः टोकरी कंडोलः तवा ऋजीशम तकिया उपधानम कोट प्रावारः धोती धौतवस्त्रम साड़ी शाटिका ढोल पटः मोटर मृत्तरः चक्की पेषणी डंडा यष्टिका कमीज कंचुकम बस्ता वेष्टनम डस्टर मार्जकः रोशनाई मसी रजिस्टर पंजिका खाट शय्या ईंधन ईंधनम चना चणकः चावल तंडुलः। व्यवहारिक व्याकरणम शब्द रूपाणि कुछ प्रमुख अकारांत पुल्लिंगम नपुंसक लिंगम आकारांत स्त्रीलिंगम इकारांत ईकारांत तथा उकारांत शब्दों के रूप स्मरणार्थ यहाँ दिए जा रहे हैं। राम अकारांत पुल्लिंगम विभक्ति एकवचनम द्विवचनम बहुवचनम प्रथमा रामः रामौ रामाः द्वितीया रामम रामौ रामान् तृतीया रामेण रामाभ्यां रामैः चतुर्थी रामाय रामाभ्यां रामेभ्यः पंचमी रामात्
रामाभ्यां रामेभ्यः। षष्ठी रामस्य रामयोः रामाणाम्। सप्तमी रामे रामयोः रामेषु। संबोधनम् हे राम, हे रामौ, हे रामाः। समान शब्द रूप बालक, छात्र, नृप, नर, बाज, अश्व, खग, मृग, जनक आदि। लता आकारांत स्त्रीलिंगम। प्रथमा लता लते लताः। द्वितीया लताम लते लताः। तृतीया लतया लताभ्यां लताभिः। चतुर्थी लतायै लताभ्यां लताभ्यः। पंचमी लतायाः लताभ्यां लताभ्यः। षष्ठी लतायाः लतयोः लतानाम्। सप्तमी लतायां लतयोः लताषु। संबोधनम् हे लते, हे लते, हे लताः। समान शब्द रूप रमा बालिका, विद्या कन्या, प्रजा आदि। मुनि इकारांत पुल्लिंगम। प्रथमा मुनिः मुनि मुनयः। द्वितीया मुनिम मुनि मुनीन्। तृतीया मुनिना मुनिभ्यां मुनिभिः। चतुर्थी मुनये मुनिभ्यां मुनिभ्यः। पंचमी मुनेः मुनिभ्यां मुनिभ्यः। षष्ठी मुनेः मुनयोः मुनीनाम्। सप्तमी मुनौ मुनयोः मुनिषु। संबोधनम् हे मुने, हे मुनि, हे मुनियः। समान शब्द रूप रवि, कवि, कपि, हरि, भूपति, अग्नि आदि। मति बुद्धि इकारांत स्त्रीलिंगम। मतिः मति मतयः। मतिं मति मतिः। मत्या मतिभ्यां मतिभिः। मतये मत्यै मतिभ्यां मतिभ्यः। मतेः मत्याः मतिभ्यां मतिभ्यः। मतेः मत्याः मत्योः मतीनाम्। मतौ मत्यां मत्योः मतिषु। हे मते, हे मति, हे मतयः। समान शब्द रूप नीति, शांति, भक्ति, स्तुति, गति, प्रकृति आदि। नदी ईकारांत स्त्रीलिंगम। नदी नद्यौ नद्यः। नदीं नद्यौ नदीः। नद्या नदीभ्यां नदीभिः। नद्यै नदीभ्यां नदीभ्यः। नद्याः नदीभ्यां नदीभ्यः। नद्याः नद्योः नदीनाम्। नद्यां नद्योः नदीषु। हे नदी, हे नद्यौ, हे नद्याः। समान शब्द रूप जननी, पुत्री, नारी, पत्नी, भगिनी आदि। साधु सज्जन उकारांत पुल्लिंगम। साधुः साधु साधवः। साधुं साधु साधून्। साधुना साधुभ्यां साधुभिः। साधवे साधुभ्यां साधुभ्यः। साधोः साधुभ्यां साधुभ्यः। साधोः साधवोः साधूनाम्। साधौ साधवोः साधुषु। हे साधो, हे साधु, हे साधवः। समान शब्द रूप गुरु, बंधु, भानु, शिशु, तरु, रिपु आदि। पितृ पिता ऋकारांत पुल्लिंगम। पिता पितरौ पितरः। पितरं पितरौ पितॄन्। पित्रा पितृभ्यां पितृभिः। पित्रे पितृभ्यां पितृभ्यः। पितुः पितृभ्यां पितृभ्यः। पितुः पित्रोः पितॄणाम्। पितरि पित्रोः पितृषु। हे पितः, हे पितरौ, हे पितरः। मातृ ऋकारांत स्त्रीलिंगम। माता मातरौ मातरः। मातरं मातरौ मातृः। मात्रा मातृभ्यां मातृभिः। मात्रे मातृभ्यां मातृभ्यः। मातुः मातृभ्यां मातृभ्यः। मातुः मात्रोः मातॄणाम्। मातरि मात्रोः मातृषु। हे मातः, हे मातरौ, हे मातरः। समान शब्द रूप स्वश्री बहिन, दुहित्री बेटी इत्यादि। अस्मद मैं सभी लिंगों में एक समान उभयलिंग। अहम आवाम वयम। माम आवाम अस्मान्। मया आवाभ्याम अस्माभिः। मह्यम
आवाभ्याम् अस्मभ्यम्, मत् आवाभ्याम् अस्मत्, मम आवयोः अस्माकं, मयि आवयोः अस्मासु। युष्मत् तुम सभी लिंगों में एक समान उभयलिंग। त्वम युवाम यूयम, त्वाम युवाम युष्मान, त्वया युवाभ्याम युष्माभिः, तुभ्यं युवाभ्याम युष्मभ्यं, त्वत् युवाभ्याम युष्मत्, तव युवयोः युष्माकं, त्वयि युवयोः युष्मासु। सर्व सब पुल्लिंगम। सर्वः सर्वौ सर्वे, सर्वं सर्वौ सर्वान्, सर्वेण सर्वाभ्यां सर्वैः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, सर्वस्य सर्वयोः सर्वेषां, सर्वस्मिन् सर्वयोः सर्वेषु। सर्व सब स्त्रीलिंगम। विभक्ति एकवचनम द्विवचनम बहुवचनम। प्रथमा सर्वा सर्वे सर्वाः, द्वितीया सर्वां सर्वे सर्वाः, तृतीया सर्वया सर्वाभ्यां सर्वाभिः, चतुर्थी सर्वस्यै सर्वाभ्यां सर्वाभ्यः, पंचमी सर्वस्याः सर्वाभ्यां सर्वाभ्यः, षष्ठी सर्वस्याः सर्वयोः सर्वासां, सप्तमी सर्वस्यां सर्वयोः सर्वासु। सर्व सब नपुंसक लिंगम। सर्वं सर्वे सर्वाणि, सर्वं सर्वे सर्वाणि, सर्वेण सर्वाभ्यां सर्वैः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, सर्वस्य सर्वयोः सर्वेषां, सर्वस्मिन् सर्वयोः सर्वेषु। इदं यः पुल्लिंगम। अयम् इमौ इमे, इमम् इमौ इमान्, अनेन आभ्याम् एभिः, अस्मै आभ्याम् एभ्यः, अस्मात् आभ्याम् एभ्यः, अस्य अनयोः एषाम्, अस्मिन् अनयोः एषु। इदं यः स्त्रीलिंगम। इयम् इमे इमाः, इमाम् इमे इमाः, अनया आभ्याम् आभिः, अस्यै आभ्याम् आभ्यः, अस्याः आभ्याम् आभ्यः, अस्याः अनयोः आसाम्, अस्याम् अनयोः आसु। इदं यः नपुंसकलिंगम। इदम् इमे इमानि, इदम् इमे इमानि, अनेन आभ्याम् एभिः, अस्मै आभ्याम् एभ्यः, अस्मात् आभ्याम् एभ्यः, अस्य अनयोः एषाम्, अस्मिन् अनयोः एषु। धातुरूपाणि। पठ पढ़ना। लट् लकारः वर्तमान काल। एकवचनं द्विवचनं बहुवचनं। प्रथमः पुरुषः पठति पठतः पठन्ति। मध्यमः पुरुषः पठसि पठथः पठथ। उत्तमः पुरुषः पठामि पठावः पठामः। लट् लकारः भविष्यत्काल। पठिष्यति पठिष्यतः पठिष्यन्ति। पठिष्यसि पठिष्यथः पठिष्यथ। पठिष्यामि पठिष्यावः पठिष्यामः। लङ् लकारः भूतकाल। अपठत् अपठताम् अपठन्। अपठः अपठतम् अपठत। अपठम् अपठाव अपठाम। लिख लिखना। लट् लकारः वर्तमान काल। लिखति लिखतः लिखन्ति। लिखसि लिखथः लिखथ। लिखामि लिखावः लिखामः। लिट् लकारः भविष्यत्काल। लेखिष्यति लेखिष्यतः लेखिष्यन्ति। लेखिष्यसि लेखिष्यथः लेखिष्यथ। लेखिष्यामि लेखिष्यावः लेखिष्यामः। लङ् लकारः भूतकाल। अलिखत् अलिखताम् अलिखन्। अलिखः अलिखतम् अलिखत। अलिखम् अलिखाव अलिखाम। हस् हंसना। लट् लकारः वर्तमान काल। हसति हसतः हसन्ति। हससि हसथः हसथ। हसामि
हसावः हसामः। लिट् लकारः भविष्यत्काल। हसिष्यति हसिष्यतः हसिष्यन्ति। हसिष्यसि हसिष्यथः हसिष्यथ। हसिष्यामि हसिष्यावः हसिष्यामः। लङ् लकारः भूतकाल। अहसत् अहसताम् अहसन्। अहसः अहसतम् अहसत। अहसम् अहसाव अहसाम। ज्ञा जानना। लट् लकारः वर्तमान काल। जानाति जानीतः जानन्ति। जानासि जानीथः जानीथ। जानामि जानीवः जानीमः। लिट् लकारः भविष्यत्काल। ज्ञास्यति ज्ञास्यतः ज्ञास्यन्ति। ज्ञास्यसि ज्ञास्यथः ज्ञास्यथ। ज्ञास्यामि ज्ञास्यावः ज्ञास्यामः। लङ् लकारः भूतकाल। अजानात् अजानीताम् अजानन्। अजानाः अजानीतम् अजानीत। अजानाम् अजानीव अजानीम। वद बोलना। लट् लकारः वर्तमान काल। वदति वदतः वदन्ति। वदसि वदथः वदथ। वदामि वदावः वदामः। लिट् लकारः भविष्यत्काल। वदिष्यति वदिष्यतः वदिष्यन्ति। वदिष्यसि वदिष्यथः वदिष्यथ। वदिष्यामि वदिष्यावः वदिष्यामः। लङ् लकारः भूतकाल। अवदत् अवदताम् अवदन्। अवदः अवदतम् अवदत। अवदम् अवदाव अवदाम। धातु तालिका। प्रथम पुरुष एक वचने। धातवः लट् लकारः लिट् लकारः लङ् लकारः अर्थ। चल चलति चलिष्यति अचलत् चलना। खेल खेलति खेलिष्यति अखेलत् खेलना। खाद खादति खादिष्यति अखादत् खाना। पा पिब पिबति पास्यति अपिबत् पीना। गम गच्छ गच्छति गमिष्यति अगच्छत् जाना। दृश् पश्य पश्यति द्रक्ष्यति अपश्यत् देखना। धाव धावति धाविष्यति अधावत् दौड़ना। पत पतति पतिष्यति अपतत् गिरना। भ्रम भ्रमति भ्रमिष्यति अभ्रमत् घूमना। वह वहति वक्ष्यति अवहत् बहना। स्था तिष्ठति स्थास्यति अतिष्ठत् ठहरना। ने नय नयति नेष्यति अनयत् ले जाना। गई गाय गायति गास्यति अगायत् गाना। इश इच्छ इच्छति एशिष्यति एच्छत् चाहना। मिलना मिलति मेलिष्यति अमिलत् मिलना। चिंत चिंतयति चिंतयिष्यति अचिंतयत् सोचना। वद वदति वदिष्यति अवदत् बोलना। भू भव भवति भविष्यति अभवत् होना। त्रि तर तरति तरिष्यति अतरत् तैरना। दा यच्छ यच्छति दास्यति अयच्छत् देना। उप जमा विश उपविशति उपवेक्ष्यति उपाविशत् बैठना। आ जमा ने आनयति आनेष्यति आनयत् लाना। आ जमा चर आचरति आचरिष्यति आचरत् करना। आ जमा करणय आकर्ण्यति आकर्णयिष्यति आकर्णयत् सुनना। नम नमति नंस्यति अनमत् प्रणाम करना।